श्रीगणेशाय नमः। श्रीदुर्गामानसपूजा स्तोत्रम्। उद्यच्चन्दन कुङ्कुमारुणपयो धाराभिराप्लाविताम् नानानर्घ्यमणिप्रवाल घटिताम् दत्ताम् गृहाणाम्बिके आमृष्टाम् सुरसुन्दरीभिरभितो हस्ताम्बुजैर्भक्तितो मातः सुन्दरि भक्त अल्पलतिके श्रीपादुकामादरात् देवेन्द्रादिभिरर्चितम् सुरगणैरादाय सिंहासनम् चञ्चत्काञ्चन सञ्चयाभिरचितम् चारुप्रभाभास्वरम् एतच्चम्पककेतकी परिमलम् तैलम् महानिर्मलम् गन्धोद्वर्तनमादरेण तरुणी दत्तम् गृहाणाम्बिके पश्चाद्देवि गृहाण शम्भुगृहिणी श्रीसुन्दरि प्रायशो गन्धद्रव्यसमूह निर्भरतरम् धात्रीफलम् निर्मलम् तत्केशान् परिशोध्य कङ्कतिकया मन्दाकिनी स्रोतसी स्नात्वा प्रोज्वल गन्धकम् भवतु हे श्रीसुन्दरि त्वन्मुदे सुराधिपति कामिनी करसलोचनाली धृताम् सचन्दन सकुङ्कुमा गुरुभरेण विभ्राजिताम् महापरिमलोज्ज्वलाम् सरसशुद्ध कस्तूरिकाम् गृहाण वरदायिनी त्रिपुरसुन्दरि श्रीप्रदे गन्धर्वामर किन्नर प्रियतमा सन्तान हस्ताम्बुज प्रस्तारैर्ध्रियमाणमुत्तमतरम् काश्मीरजा पिञ्जरम् मातर्भास्वर भानुमण्डल लसत्कान्ति प्रदानोज्ज्वलम् चैतन्निर्मलमातनोतु वसनम् श्रीसुन्दरि त्वन्मुदम् स्वर्णाकल्पित कुण्डले श्रुतियुगे हस्ताम्बुजे मुद्रिका मध्ये सारसनानि तम्बफलके मञ्जीरमङ्घ्रिद्वये हारो वक्षसि कङ्कणौ क्वनरणत्कारौ करद्वन्द्वके विन्यस्तम् मुकुटम् शिरस्य नुदिनम् दत्तोन्मदम् स्तूयताम् ग्रीवायाम् धृतकान्तिकान्तपटलम् ग्रैवेयकम् सुन्दरम् सिन्दूरम् विलसल्ललाटफलके सौन्दर्यमुद्राधरम् राजत्कज्जलमुज्ज्वलोत्पलदल श्रीमोचने लोचने तद्दिव्यौषधि निर्मितम् रचयतु श्रीशाम्भवि श्रीप्रदे अमन्दतरमन्दरोन्मथित दुग्ध सिन्धोद्भवम् निशाकर करोपमम् त्रिपुरसुन्दरि श्रीप्रदे गृहाणमुखमीक्षितुम् मुकुरबिम्बमाभिद्रुमैर्विनिर्मितमगच्छिदेरतिकराम्बुजस्थायिनम् कस्तूरीद्रव चन्दना गुरुसुधाधाराभिराप्लावितम् चञ्चम्पकपाटलादिसुरभिद्रव्यैः सुगन्धीकृतम् देवस्त्रीगणमस्तकस्थितमहारत्नादिकुम्भव्रजैरम्भः शाम्भवि सम्भ्रमेण विमलम् दत्तम् गृहाणाम्बिके कल्लारोत्पलनागकेसर सरोजाख्यावली मालती मल्लीकैरवकेतकादिकुसुमैरक्ताश्वमारादिभिः पुष्पैर्माल्यभरेण वै सुरभिना नानारसस्रोतसा ताम्राम्भोजनिवासिनीम् भगवतीम् श्रीचण्डिकाम् पूजये मांसी गुग्गुल चन्दना गुरुरजः कर्पूरशैलेयजैर् माध्वीकैः सह कुङ्कुमैः सुरचितैः सर्पिर्भिरामिश्रितैः सौरभ्यस्थिति मन्दिरे मणिमये पात्रे भवेत् प्रीतये धूपोऽयम् सुरकामिनी विरचितः श्रीचण्डिके त्वन्मुदे घृतद्रव परिस्फुरद्रुचिररत्नश्चान्वितो महातिमिरनाशनः सुरनितम्बनी निर्मितः सुवर्णचषकस्थितः सघनसारभर्त्यान्वितस्तव त्रिपुरसुन्दरि स्फुरति देवि दीपो मुदे जाति सौरभ निर्भरम् रुचिकरम् शाल्योदनम् निर्मलम् युक्तम् हिङ्गुमरीच जीरसुरभिद्रव्यान्वितैर्व्यञ्जनैः पक्वान्नेन स पायसेन मधुना दद्याद्य सम्मिश्रितम् नैवेद्यम् सुरकामिनी विरचितम् श्रीचण्डिके त्वन्मुदे लवङ्गकलिकोज्ज्वलम् बहुलनागवल्लीधलम् सजातिफलकोमलम् सघनसारपूगीफलम् सुधामधुरिमाकुलम् रुचिररत्नपात्रस्थितम् गृहाणमुखपङ्कजे स्फुटितमम्बताम्बूलकम् शरदप्रभव चन्द्रमः स्फुटितचन्द्रिका सुन्दरम् गलत्सुरतरङ्गिणी ललितमौक्तिकाडङ्गरम् गृहाण नवकाञ्चन प्रभवदण्डखण्डोज्ज्वलम् महात्रिपुरसुन्दरि प्रकटमात्रपत्रम् महत् मातस्त्वन्मुदमातनोतु सुभगस्तेभिः
सद्यो हृद्यवदत्यनारदशुकव्यासादि वाल्मीकिभिः स्वे चित्ते क्रियमाण एव कुरुतां शर्माणि वेदध्वनिः स्वर्गाङ्गने वेणुमृदङ्ग शङ्खा भेदी निनादैरुपगीयमाना कोलाहलैराकलिता तवास्तु विद्याधरे नृत्यकला सुखाय देवी भक्तिरस भावित वृत्ते प्रीयतां यदि कुतोऽपि लभ्यते तत्र लौल्यमपि सत्फलमेकं जन्मकोटिभिरपीह न लभ्यम् एतैः षोडशभिः पद्यैरुपचारोपकल्पितैः यः परां देवतां स्तौति स तेषां फलमाप्नुयात्।